श्रीविष्णुस्तुतिः अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवाक्कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवाक्कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवाक्कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवाक्कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवाक्कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं
संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेः श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा
मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा
समञ्जसत्वाविरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विशुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवाक् कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वाविरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विशुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवाक् कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वाविरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विशुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवाक् कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वाविरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विशुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवाक् कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वाविरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विशुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवाक् कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं
न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वाविरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वाविरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वाविरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वाविरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वाविरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते
गृणीत्वा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीत्वा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीत्वा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीत्वा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीत्वा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्षददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात् अहं हरे तव पादेकमूल
दासानुदासो भवितास्मि भूयः मनः स्मरेता सुपर्तेर्गुणास्ते गृणीतवा कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सरतराशुधार्ताः प्रियं प्रियेव विषुतं विषण्णा मनोरविन्दाक्ष ददृक्ष्यते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहे श्वासक्तचित्तस्य न नाथ भूयात्।